तस्याः सूक्ष्मादिभेदेन वाग्देवीं तां वयं नुमः। चतुर्मुखमुखाम्भोजशृङ्गाटकविहारिणीं नित्यं प्रगल्भवाचालां वाग्देवीं समुपास्महे। अत्र सभायां समुपस्थिताः अस्माकम् आचार्यकल्पाः शुक्लवर्याः, आचार्याः मिश्रवर्याः, पुरतः दृश्यमानाः वैयाकरण शिरोमणयः प्रमोदकुमार शर्मा महाभागाः, अध्यक्षपादाः अधुनैव बहिर्गताः। कार्यक्रमस्य सञ्चालिकारूपेण वर्तमाना ज्योतिवर्या अथ च सर्वेपि समुपस्थिताः अत्र सभायां भवन्तः विनेयाः शोधिच्छात्राः, स्नातकोत्तरच्छात्राः, अन्ये ये संस्कृतं शुश्रूषवः, संस्कृताभिमानिनः, संस्कृतप्रेमिणः, अहं सर्वप्रथमं धन्यवादवचोभिः संस्थानमेतं योजयामि यन्माम् अत्र समाहूयते, मां सत्कृतवन्तः। यथा संस्कृतसप्ताहः सर्वत्रापि अस्माभिः मान्यते, संस्कृतस्य विषये काचिदपि चर्चा संस्कृतमातुः समर्चा एव वर्तते। तर्हि तस्यां समर्चायां वयमपि अत्र समाहूताः इति धिया भवन्तः सर्वेपि अस्य संस्थानस्य संस्कृतकुटुम्बकम् अधिकृत्य येऽपि वर्तन्ते ते सर्वेपि मत्पक्षतः धन्यवादान् अर्हन्ति। ह्यः एव अध्यक्षपादैः अहं आदिष्टः वस्तुतः यत् अत्र आगन्तव्यम् अथ च किञ्चित् भाषितव्यम्। मया विषयः एतस्य ज्ञातः यत् भारतीयज्ञानपरम्परामधिकृत्य किञ्चित् भाषितव्यमिति। सद्यः एव अस्माभिः किञ्चित् विशिष्टं कार्यम् अक्रियत। तत्कार्यमासीत् भारतीया या ज्ञानपरम्परा वर्तते सा निरन्तरं प्रवाहशालिनी अस्ति। तस्याः प्रवाहशालितायां सत्यां के प्रविधयः सन्ति यान् प्रविधीन् उपयुज्य अस्माकीना भारतीया परम्परा प्रतियुगं प्रतिनवतां धत्ते। कालः गच्छति एव, यथा आचार्यैः वरखेडिवर्यैः कथितं, कालः गच्छति तथापि अस्माकं ग्रन्थाः, अस्माकं ऋषयः, अस्माकं प्रमाणानि कथं पर्युषितानि न भवन्ति, कथम् अभिनवानि निरन्तरं जायन्ते। वस्तुतः प्रतियुगं समाजस्य आवश्यकताः परिवर्तन्ते, समाजस्य समस्याः परिवर्तन्ते, नवाः समस्याः पुरातनैः करणैः वयं समाधातुं न शक्नुमः। परन्तु भारतीया परम्परा तादृशी वर्तते या काञ्चिदपि पुरातनीं परम्परां स्वकीयां न खण्डयति, सर्वानपि गृहीत्वा अग्रे प्रचलति। तर्हि अग्रिमे युगे परिवर्तिते अग्रिमे युगे आगच्छन्तु कोई और आ जाएगा एक सीट पे। परिवर्तिते अग्रिमे युगे कथं तेषां नवीनीकरणं कथं जायते। तर्हि भारतीयज्ञानपरम्परायाः प्रत्यर्थभूतं यदपि विद्यते तत् वस्तुतः वर्तते औपनिवेशिकवादः। औपनिवेशिकं यत् मानसिकता औपनिवेशिकी वर्तते अस्मासु आहिता, सा काचित् रिपुभूता प्रत्यर्थीभूता अस्माकं सर्वेषाम् अस्ति। किं कारणम्? उपनिवेशः यथा भवन्तः जानन्ति एव, भारतम् शताब्देभ्यः औपनिवेशिकताम् अनुभूतवदस्ति। तत्र आङ्ग्लानां यः उपनिवेशवादः आसीत् सः कश्चित् विशिष्टप्रकारकः आसीत्। किं कारणं?
पूर्वमपि भारतं वैदेशिकानाम् अधि आसीत्, वैदेशिकेषु अधि आसीत्, अधिकृतौ आसीत्, परन्तु ते नाशक्नुवन् भारतस्य चेतनां खण्डयितुम्। आङ्ग्लाः अशक्नुवन् भारतस्य चेतनां खण्डयितुं। कथमिति चेत् ते भारतस्य सनातनतां, सनातनीं परम्परां ते खण्डितवन्तः। कथं खण्डितवन्तः? ते कालस्य या अस्माकीना धारणा विद्यते सा धारणा एव खण्डिता। ते कथितवन्तः यत् भवताम् अतीतम् अत्यन्तं चारु आसीत् इति अस्माकमपि सन्मतं। वयमपि तत्र कार्यं कुर्मः, वयमपि वेदान् पठामः, उपनिषदः जानीमहे यत् बहूनि सुन्दराणि वस्तूनि वर्तन्ते, परन्तु तत्सर्वम् अतीतगतं वस्तु वर्तते। अधुना तस्य प्रवाहः नास्ति, तस्य प्रवाहः अधुना न विद्यते। अधुना आधुनिके काले भवन्तः सर्वेपि कालबाह्याः सञ्जाताः। ते कथम् एतत् कृतवन्तः? वरं वस्तुतः तेषां संस्कृतौ एतादृशं वस्तु वर्तते यत् ते कालं सनातनतया द्रष्टुं न शक्नुवन्ति। दौर्भाग्येन किमस्ति तत्र कारणं? तत्र कारणमस्ति यत् तेषां संस्कृतिः या वर्तते सा प्रॉफिटिक कल्चर इति कथयितुं शक्यते। प्रॉफिटिक किं भवति? पैगम्बरः कश्चित् आगच्छति, सन्देशहरः कश्चित् आगच्छति, नवीनान् नियमान् आदाय आगच्छति, न्यू टेस्टमेंट आगच्छति। यदा न्यू टेस्टमेंट आगच्छति तदा ओल्ड टेस्टमेंट समाप्तं भवति, कालबाह्यं भवति, विड्रॉन भवति, मनसूख इति कथ्यते। नवे सन्देशहरे समागते परमेश्वरस्य नवीने नियमे समुपस्थिते सर्वेपि प्राचीनाः नियमाः अधुना कालबाह्याः भवन्ति। अब्राह्मिक रिलीजन यदपि वर्तते तत्र सर्वत्रापि एतत् दृश्यते, परन्तु अस्माकीना परम्परा तादृशी नास्ति। वस्तुतः तेषां संस्कारे एव कालस्य खण्डता दृश्यते। प्रायः समाज सुधारकाः ये सन्ति तेपि एतदेव कुर्वन्ति। ते कालं खण्डद्वये कुर्वन्ति। रिमोट पास्ट एकं वर्तते, रिसेंट पास्ट एकं वर्तते। यत् रिसेंट पास्ट अस्ति, यत् निकटतमं भविष्यं वर्तते, तत् ते निन्दन्ति, भूतं ते निन्दन्ति। किञ्चित् तादृशं भूतं ते कल्पयन्ति यत्र सर्वमपि सम्यक् आसीत्, तद्भूतं ते अर्हन्ति, तद्भूतं ते समर्चयन्ति। तमेव भूतकालं पुनरपि आनेतुम् अत्र ते प्रयतन्ते वर्तमाने। परन्तु भारतीय संस्कृतिः कीदृशी वर्तते, भारतीय ज्ञान परंपरा कीदृशी वर्तते? तत्र कस्मिंश्चिदपि काले जनितं ज्ञानं कदाचिदपि कालबाह्यं न भवति। एतदेव एतस्य सनातनता अस्ति। सनातन्यां संस्कृतौ कालस्य यत् स्वरूपं वर्तते तदपि अद्भुतमस्ति। तत् वस्तुतः चक्राकारकमस्ति। सूर्याचन्द्रमसौ धाता यथा पूर्वम् अकल्पयत्, तत् लीनियर नास्ति, रैखिकं नास्ति, तत् चक्राकारकमस्ति। चक्राकारकं केवलं चक्राकारकम् अस्ति इत्युक्ते केवलं तदेव वस्तु पुनः पुनः परिवर्तते इति न। चक्राकारकमस्ति, परन्तु तत् उपरि अपि गच्छति। तस्मात् चक्राकारकम् इति स्थाने शङ्खवलयाकारकमस्ति इति वक्तव्यं। शङ्खे वलयाः सन्ति, भवन्तः पश्यन्ति एव। तर्हि चक्र सर्क्युलर अस्ति, परन्तु रिग्रेसिव् नास्ति, वस्तुतः प्रोग्रेसिव् अस्ति। उपरि गच्छति, ऊर्ध्वं गच्छति, न तु अधः गच्छति। वेदेषु कथितमस्ति खलु, उद्यानं ते पुरुषनावयानं, हे पुरुष त्वया उद् गन्तव्यम्, उदुत्यं जातवेदसम् इत्यादि, न तु अधः गन्तव्यम्। तर्हि वैदेशिकैः दौर्भाग्येन एतस्मिन् विषये ते सफलीभूताः यत् अस्माकं परम्परां ते खण्डितवन्तः कालद्वये, अतीतमेकं वर्तमानमेकं। परन्तु अस्माकं या चेतना अस्ति, भारतीया चेतना, तत्र
यदपि अतीतं वर्तते तत् वर्तमाने यदपि वर्तमानं वर्तते तत् अतीतस्यैव पुनरवतारः अस्ति। अतएव अस्माकं चेतनायाम् अतीतवर्तमानयोर्मध्ये वैपरीत्यं नास्ति। ओल्ड एंड न्यू सामान्यतया वयम् एतत् उभयमपि एक वैपरीत्येन पश्यामः, परन्तु भारते तथा नास्ति। वेदान् स्मरन्तु, तत्र पुराणी युवतिः तथा फ्रेजेस् वर्तन्ते, तथा वाक्यांशाः सन्ति यत्र उभयमपि सहैव आगच्छति। उषा कीदृशी अस्ति? पुराणी अस्ति परन्तु युवतिः अस्ति। पुराणशब्दस्यैव अर्थः निरुक्तकृता यास्केन किं कथितं भवन्तः जानन्ति एव। पुरा अपि नवं भवति। तर्हि पुरा नवयोर्मध्ये किञ्चित् वैषम्यं वैपरीत्यं वयं न पश्यामः। सर्वमपि नवीनं यदस्ति, सर्वमपि नवीनं यद्वर्तते तत् पुरातनस्य चितायां स्वकीयमासनं न गृह्णाति, अपि तु तदेव पुरातनमेव पुनः पुनः आगच्छति। भूतग्रामस्य एवायं भूत्वा भूत्वा प्रलीयते इति भगवान् कथयति। तदेव सर्वमपि वस्तु पुनः वयं पश्यामः। अथैव अस्माकं धर्मशास्त्रस्य ये प्रविधिः अस्ति तादृशी नास्ति यत् पूर्वस्य कस्यचित् ऋषेः खण्डनं, पूर्वस्य ऋषेः अभिप्रायान् वर्तमानसमस्यानुगुणं परिवर्तनम् इति अस्माकं प्रविधिः वर्तते। याज्ञवल्क्य स्मृतौ बहवः तादृशाः विधयः सन्ति याः मनुमतिक्रामन्ति, परन्तु मनुं खण्डयित्वा न। तस्य मेधातिथिः यः वर्तते अथवा मिताक्षराकारः वर्तते याज्ञवल्क्यस्य टीकाकारः, सः भूयसा तानि वस्तूनि तान् विधीन् अतिक्रामति, परन्तु सः एवं न कथयति यत् पुरातनाः ऋषयः अप्रामाणिकाः। सः कथयति पुरातनस्य ऋषेः वस्तुतः अभिप्रायः एष एव यत् अहं कथयामि। सा निबन्धकारः कथं कथयति? नवीनाः याः युगानुकूलाः समस्याः सन्ति ताः समस्याः अनुगुणं, तेषां समस्यानाम् अनुगुणं सः सर्वानपि पुरातनान् विधीन् नवीनान् करोति। तर्हि परिवर्तितेऽपि काले पुरातनं सर्वमपि नवीनायते। अथ च तस्मिन् नवीनीभवने किञ्चित् केचन प्रविधयः सन्ति। ते प्रविधयः कीदृशाः सन्ति? अस्मिन् अल्पीयसि काले अहं ते मुख्यतः 4 प्रविधयः सन्ति। अस्मिन् सीमिते काले अहं किञ्चिदेव उदाहरणपुरस्सरं भवतां पुरतः आनेष्यामि तत् सर्वं। अधुनापि यथा अमेरिकन् ओरियेण्टलिसं भवन्तः जानन्ति एव, तस्य प्रचारम् अत्यन्तं तीव्रतरं सञ्जातं यत् संस्कृतं मृतमिति। 12 शतकादनन्तरम् अथवा 18 शतकादनन्तरं संस्कृते काचिदपि उत्पादकता नावशिष्टा इति ते कथयन्ति। तत्र किं कारणं? तत्र तदेव कारणं यत् पूर्वं भवन्तः अत्यन्तम् उत्पादनशीलाः उत्पादैष्णवः अभूवन्, परन्तु अधुना तत्र बिन्दुमात्रमपि नावशिष्यते। एतत् तेषां वस्तुतः दुरभिसन्धिः अस्ति यत् अस्माकीना चेतना कालद्वये खण्डद्वये खण्डिता भवेत्। तत् ते दुर्भाग्यवशात् तेषां यत् दुरभिसन्धिः अस्ति तस्मिन् ते सफलीभूताः अपि भवन्ति। परन्तु एतस्य खण्डनार्थम् अस्माभिः किं करणीयं? तेषां खण्डनार्थम् अस्माभिः सर्वप्रथमम् एतत् ज्ञातव्यं यत् अस्माकं परम्परायाः ज्ञानपरम्परायाः वास्तविकं स्वरूपं किमस्ति। तत् स्वरूपमस्ति निरन्तरता, सनातनता, निरन्तरप्रचरिष्णुता, पुनः पुनः कालानुगुणं नवीनसमस्यानां समाधानाय
पुनरवतारः, सः पुनरवतारः अत्यन्तं सम्यक्तया अस्माभिः ज्ञातव्यं। तदेव अधिकृत्य अहं किञ्चित् अत्र भाषिष्ये। तर्हि भारतस्य या आत्मप्रतिमा अस्ति सा आत्मप्रतिमा खण्डिता भवति। तस्मादेव कारणात् अस्माकीना या शक्तिः अस्ति सा शक्तिः निरन्तरतायाम् अस्ति। सा निरन्तरता यदा खण्ड्यते तदा अस्माकम् आत्मप्रतिमा खण्डिता भवति। अस्माकं मॉडर्निटी यद्वर्तते तत् एसेन्शियल् मॉडर्निटी नास्ति, तत् प्रोसेस् मॉडर्निटी वर्तते। तत् निरन्तरतया वर्तमाना काचित् आधुनिकता वर्तते। सा आधुनिकता अतीतस्य प्राचीनतायाः विरोधिनी नास्ति इति अस्माभिः सम्यक् ज्ञातव्यं। तर्हि या परम्परा अस्ति सः शब्दः एव भवन्तः जानन्ति। परपर इत्याभ्यां शब्दाभ्यां निर्मितः कश्चन शब्दः वर्तते। तस्य अतीत पूजा तस्य अर्थः नास्ति। तस्य अर्थः वर्तते निरन्तरं वर्तमानता, ऊर्ध्वोर्ध्वमारोह्य यदर्थतत्त्वं, निरन्तरम् ऊर्ध्वारोहणं तस्य भावः वर्तते। परन्तु सहैव तत्र एषोऽपि भावः वर्तते यत् यदपि गतमस्ति तद्वस्तुतः गतं नास्ति। यतः तत्सर्वमपि आहत्य एकीकृत्य वयं चलामः। तस्मात् कारणात् किं भवति? तस्मात् कारणात् अस्माभिः बहवः लाभाः लभ्यन्ते। के लाभास्ते सन्ति? प्रथमं तावत् अस्माकीना साभ्यतिकी गम्भीरता या वर्तते, सहिष्णुः, झञ्झावात सहिष्णुः या अस्माकीना साभ्यतिकी गम्भीरता वर्तते, सा अस्मादेव सनातन संस्कृतेः आगता अस्ति। तस्य मूलानि तथा गम्भीराणि सन्ति। अथ च द्वितीयं वस्तु वर्तते वैकल्पिकता। या अस्मासु वैकल्पिकता दृश्यते, एतदपि कर्तुं शक्यते तदपि कर्तुं शक्यते। समान मीमांसकाः सम्यक् जानन्ति यत् कथं यदा समान बलवत्ता भवति तर्हि विकल्पः भवति। वैकल्पिकता भारते विधीनां, धर्मे, आचरणे सर्वत्र दृश्यते। तत् कथमस्ति? तत् एतेषां सर्वस्याः परम्परायाः योगपद्येन माननेन एव सम्भवति। यथा अग्रे अहं किञ्चित् कथयिष्यामि। तर्हि परम्परा किं करोति? युगानुगुणम् आत्मनीनस्य परिधेः परिष्कारं करोति। परिष्कारं कीदृशं भवितुं शक्नोति? कीदृग्विधं भवितुं शक्नोति? चतुर्विधं भवितुं शक्नोति। ये परम्परायाः ये आचाराः सन्ति, व्यवहाराः सन्ति, ते कदाचित् विस्तीर्यन्ते। परिधौ विस्तारं करोति परम्परा। प्रथमः प्रविधिः। द्वितीयः प्रविधिः सः ते आचाराः कदाचित् संक्षिप्यन्ते। युगानुगुणं ते संक्षिप्यन्ते। यदा तत्र अनुत्पादकता दृश्यते तदा ते संक्षिप्यन्ते अपि। कदाचित् तेषां पुनः परिभाषणं भवति। तेषां व्याकरणदृशा अथवा व्याकरणं तत्र महत् साहाय्यम् आचरति, वयं जानीमः एव। एकस्यैव वस्तुनः, एकस्यैव ब्राह्मणशब्दस्य वैदिकी परम्परा कथं गृह्णाति? बुद्धः तं ब्राह्मणशब्दम् अखण्डयन्नपि तस्य शब्दस्य नवीनान् अर्थान् उद्भावयति। ब्राह्मणवर्गे धम्मपदस्य ऋषिशब्दः वर्तते एकस्मिन् अस्माकं वैदिकपरम्परायां ऋषिर्दर्शनात् यैः वेदमन्त्राः दृष्टाः ते ऋषयः, परन्तु जैनैः कथितं न। ऋषयः ते वर्तन्ते येषां निर्जरा प्रारब्धा वर्तते। ऋष् धातोः ते तस्य निर्माणं कुर्वन्ति। तर्हि कथम् अस्माकं शास्त्रीयपरम्परा व्यवहारं समीकरोति? एषः तृतीयः प्रविधिः। पुनः परिभाषणं, तेषां शब्दानां पुनः परिभाषणं, शब्दानां नवीने युगानुकूले अर्थे तेषां योजनं।
अत्यन्तं रुचिकरः एषः प्रविधिः। चतुर्थः तावत् प्रविधिः वर्तते, यदा पूर्वैः कैश्चिदपि प्रविधिः कार्यं न सिद्ध्यति, तदा चतुर्थः प्रविधिः भवति तस्य पूर्णतः परित्यागः। परम्परायां काश्चन रूढयस्तथा जायन्ते ये अनुत्पादकाः भवन्ति। सामान्यतया अस्माकीना परम्परा तेषां व्यवहाराणां पूर्णतः परित्यागं न करोति। वस्तुतः रूढिः यदा स्वपरम्परायां रूढिः भवति, सा रूढिः परम्परायाः अपि अग्रे सारणे हेतुभूतः भवति। अन्येषां रूढिः, स्वकीयां रूढिं त्यक्त्वा अन्येषां रूढिं यदि वयं गृह्णीमः तर्हि अस्माकं समूलनाशः एव भवति। अस्माकीना या रूढिः वर्तते तस्य समीकरणं कदाचित् संक्षेपेण, कदाचित् विस्तारेण, कदाचित् पुनः परिभाषणेन, तथापि यदि न भवति, सः न गच्छति, अनुत्पादकतां न जहाति, तदा तस्य पूर्णतः परित्यागः अपि अस्माकं शास्त्रेषु उपदिष्टं वर्तते। कलिवर्ज्यानि वर्तन्ते धर्मशास्त्रेषु, 55 मितानि कलिवर्ज्यानि सन्ति। प्राचीनानि कलिवर्ज्यानि, शास्त्रीयाणि कलिवर्ज्यानि वर्तते। ते व्यवहाराः ये कलियुगे व्यवहर्तुं योग्याः न सन्ति। यथा यज्ञेषु हिंसा, अथवा यज्ञेषु बहूनि तादृशानि वस्तूनि वर्तन्ते। ते अधुना कलौ कदाचित् ते व्यवहारयोग्याः आसन्, परन्तु परिवर्तिते काले अनुत्पादकतया तेषां व्यवहारः अधुना उत्पादकः नास्ति। लोकविद्विष्टं सञ्जातं तत्। धर्मस्य स्वयं मनुः प्रतिपादयति, लोकविकृष्टमेव वा यस्य प्रतीपे, यस्य वैपरीत्ये, यस्य विरोधे जनानां स्वरः उत्तिष्ठति, सः धर्मस्य परिधेः बहिर्गच्छति। लोकविकृष्टं कदाचिदपि धर्मतया भवितुं न शक्नोति। एतस्य व्याख्यां कुर्वन् कुल्लूकभट्टः कथयति, यथा यज्ञेषु गोवधादिः यदा कदाचित् भवति स्म, तत्र न विद्यते सन्देहलेशः। अस्माकं पार्श्वे बहूनि प्रमाणानि विद्यन्ते, परन्तु अधुना न वयं कुर्मः। तदा कुर्वन्तः आसन्। एतेन एतन्नायाति यत् वयम् अधुनापि तान् सर्वान् दोषान् आहत्य चलामः अग्रे, नैव। अस्माकं धर्मशास्त्रकारैः एषः अधिकारः दत्तः अस्मभ्यं। ते कथयन्ति एतत् अत्यन्तं स्वाभाविकम्। अन्यः कृतयुगे धर्मः, स्वयं मनुः ब्रवीति, कृतयुगे अन्यः धर्मः कश्चन वर्तते, द्वापरे अन्यः धर्मः। किं कारणं? समाजः परिवर्तते, परन्तु सहैव एतत् ज्ञातव्यं, कस्यचित् एकस्य जनस्य विवेकशाली अपि भवतु तस्मादपि कस्यचित् एकस्य जनस्य आचारेण अथवा कथनेन कदाचिदपि धर्मशास्त्रम् अथवा धर्मशास्त्रस्य विधयः अथवा सामाजिकव्यवहाराः परिवर्तितुं न शक्यन्ते। तर्हि जनसामान्यस्य इच्छया तद्भवति। यथा रूसो कथयति खलु, विधेः मूलं किमस्ति? जनरल विल वर्तते, सामान्य इच्छा वर्तते। यस्य व्यवहारस्य विरोधे जनाः भवन्ति, सः व्यवहारः धर्मे आगन्तुं न शक्नोति। तर्हि सदाचारः धर्मस्य मूलं वर्तते। धर्मस्य परिधेः बहिष्करणे किं मूलं? लोकविक्रोशः, लोकविद्वेषः। तर्हि प्रथमं तावत् प्रविधिं किञ्चिदेव वयं कथयामः। परम्परा आत्मानं विस्तृणोति, तस्य विस्तारं करोति। वस्तुतः समाजः निरन्तरं परिवर्तते, अथ च अस्माकं पूर्वजैः यत् कथितं यत् कृतमस्ति तत् सर्वमपि अस्माकं यथा तथं गृह्यते। परन्तु समाजे निरन्तरं परिवर्तिते सति अन्यस्यापि वस्तुनः आवश्यकता भवति। अन्येपि विकल्पाः आवश्यकाः भवन्ति, ये कथं आनीयन्ते तस्य एव परम्परायाः
किञ्चित् विस्तारं वयं कुर्मः। यथा वेदाः तत्र प्रमाणं, वेदस्य एक एव मन्त्रः वर्तते, परन्तु तस्य मन्त्रस्य विधानि व्याख्यानानि क्रियन्ते। तेषां व्याख्यानानां मूलं किमस्ति? तत्र मूलं वर्तते सर्वमुखत्वं वेदानां। दुर्गाचार्यः वर्तते, भवन्तः जानन्ति, निरुक्तशास्त्रस्य व्याख्याकृत् दुर्गाचार्यः। सः कथयति, यथा कश्चिदश्वः स्यात्, सः चालकस्य वाहकस्य गुणेन विशिष्टानि स्वकीयांश्चालान् प्रदर्शयति, स्वकीयाः गतिः प्रदर्शयति। तथैव वेदोऽपि व्याख्याकर्तृवैशिष्ट्येन अर्थवैशिष्ट्यानि प्रददाति। वयं जानीमहे, तत्र यासकालादेव आधियाज्ञिकं व्याख्यानं भवति, आधिदैविकमपि व्याख्यानं भवति। परन्तु एतत् ज्ञातव्यं यत् ऐतिहासिकं व्याख्यानमपि भवति। एतत् परन्तु ज्ञातव्यं यत् यः आधिदैविकं व्याख्यानं स्वीकरोति सः आधियाज्ञिकं व्याख्यानं तस्य व्याख्यानस्य विरोधं करोति इति न, सः सर्वमपि गृह्णाति। अग्रे वयं यथा पश्यामः, आध्यात्मिक्यः व्याख्याः सञ्जाताः। दयानन्द सरस्वती महाभागस्य अन्या एव काचित् व्याख्या वर्तते, अरविन्दस्य काचित् अन्या व्याख्या अद्यापि निरन्तरं प्रचलति। गोविन्दचन्द्र पाण्डेयस्य यदि भवन्तः पश्यन्तु तर्हि स्थाने स्थाने तेन वेदमन्त्राणां विशिष्टा विचित्रा व्याख्या क्वचित् कृता वर्तते। तर्हि निरन्तरं वेदव्याख्यायाः इदमेकम् उदाहरणं वर्तते केवलं, यत् कथम् अस्माकं परम्परा आत्मानं विस्तृणोति, विस्तारं करोति तस्य। यदा एक एव मन्त्रः वर्तते, चत्वारि शृङ्गा, त्रयो अस्य पादा, द्वे शीर्षे, सप्तहस्तासो अस्य। महोदेवो मर्त्या आविवेश। कश्चन महान् देवः वर्तते, यः मर्त्येषु अन्तः प्रविष्टः वर्तते। सः कः देवः इति विषये भूयांसः व्याख्याकाराः भूयस्तया वर्णयन्ति। कश्चित् सूर्यः इति कथयति, यथा श्लोकवार्तिककारः। महाभाष्यकारः कथयति, सः महान् देवः शब्दः वर्तते, महता देवेन न साम्यं स्यादित्यधेयं व्याकरणमिति सः कथयति। अन्ये विशिष्टतया विभिन्नतया व्याचक्षते। तर्हि अस्माभिः एतत् ज्ञातव्यं यत् एतासां सर्वासां व्याख्यानां शनैः विकासः सञ्जातः अस्ति। ऋग्वेदेऽपि कथितम् ओह ब्राह्मणाः इति केचन आसन्, ये वेदार्थमधिकृत्य ऊहं सदैव कुर्वन्तः आसन्। तर्कं ऋषिं प्रादुः प्रायच्छन् इति निरुक्तकारः यास्कोऽपि ब्रूते। सः कथयति यत् ऋषिषु अपक्रामत्सु यदा ऋषयः अस्मात् विश्वात् अपगताः, तेषां युगं समाप्तं, तदा जनाः अपृच्छन् कः नः ऋषिः भविष्यति, अस्माकं ऋषिः कः भविष्यति। तर्हि सः कथितवान् परमात्मा यत् तर्कः एव भवतां ऋषिः। तर्हि सत्तर्कवशात् परम्परायाः पुनः पुनः विस्तरणं जायते। भूयः अन्याः प्रकाराः अपि सन्ति तस्य दर्शनस्य। यथा ये यज्ञाः आसन् पूर्वं, भौतिकाः यज्ञाः आसन्, तेषां यज्ञानां आध्यात्मिकीकरणं। यथा भगवद्गीतायां भवन्तः पश्यन्तु, यज्ञानां जपयज्ञोऽस्मि सः कथयति, श्रेयान् द्रव्यमयाद्यज्ञात् ज्ञानयज्ञः परन्तप। परन्तु केवलं भगवद्गीतायामेव न, भवन्तः यदि ब्राह्मणग्रन्थेषु द्रक्ष्यन्ति तर्हि शतपथब्राह्मणे अग्निहोत्रावयवोपासना कश्चन तत्र प्रसङ्गः वर्तते। सः तत्र विदेह जनकस्य अथ च याज्ञवल्क्यस्य मध्ये काचन वार्ता प्रस्तुता अस्ति। जनकः पृच्छति, यदा भौतिकानि वस्तूनि
यदि नश्येरन् तदा केन सह अस्माकं यज्ञः केन वस्तुना भविष्यति। यदि जलं यदि यवं समाप्नोति, यदि पिष्टकं समाप्नोति, यदि जलं समाप्नोति, यदि सर्वमपि समाप्नोति, तर्हि अग्निहोत्रस्य यः नित्यः विधिः वर्तते तस्य नित्यस्य विधेः परिपालनं कथं भवति। तदा याज्ञवल्क्यः कथयति यत् श्रद्धा एव पवित्रा अग्निः वर्तते, तत्र सत्यमेव घृतमस्ति। श्रद्धायां सत्यस्य हवनमेव वस्तुतः हवनमस्ति। तर्हि वयं पश्यामः कथम् अस्माकीनां परम्परा आगच्छति भौतिकतायाः यज्ञानां भौतिकस्वरूपात् यज्ञानाम् आध्यात्मिकं स्वरूपं प्रति। परन्तु एतत् ज्ञातव्यं यत् यज्ञस्य यद् आध्यात्मिकं स्वरूपमस्ति तद् भौतिकं स्वरूपं न विरुणद्धि, तस्य विरोधं न करोति। एतत् अत्यन्तं सम्यक्तया ज्ञातव्यं। यद्यपि भगवान् कथयति यत् श्रेयान् द्रव्यमयात् यज्ञात् ज्ञानयज्ञः परन्तप, परन्तु ज्ञानयज्ञे समर्थितेऽपि सति सः कदाचिदपि भौतिकं यज्ञं न विरुणद्धि। न निरग्निर्न चाक्रियः स कथयति। यः अग्निं त्यजति सः सन्यासी भवितुं न शक्नोति। षष्ठस्य अध्यायस्य प्रथमे श्लोके सः कथयति। तर्हि नव प्रयोगाः भवन्ति समाज परिवर्तनानुगुणं, परन्तु पूर्वतनाः ये प्रयोगाः सन्ति, पूर्वतनी या विशिष्टता वर्तते सा विशिष्टता न हीयते। तस्मात् कारणात् किं भवति, अस्मासु विकल्प बाहुल्यं भवति। एषा अस्माकं निधिः वर्तते, अस्माभिः सम्यक् ज्ञातव्यम् एतत्। कस्मात् कारणात् भारतीयेषु विकल्प बाहुल्यं वर्तते, स्वातंत्र्य बाहुल्यं वर्तते। अस्माकं शास्त्राणि शरीयत्वत् न वर्तन्ते। यत् यदा एकदा ईश्वर पार्श्वतः आगतं तत् प्रलयकालम् आकल्पान्तं कयामत् पर्यन्तं तत् परिवर्तितं न भवति। एवं नास्ति। यद्यपि तत्र वर्तन्ते अपरिवर्तमानानि अपरिवर्तनीयानि वस्तूनि, एतत् ज्ञात्वा अस्माभिरेतत् न मनसि निधातव्यं यत् अस्माकं परम्परायाम् अथवा अस्माकं धर्मे किञ्चित् स्थिरं वस्तु एव नास्ति। यथा अपि करोतु तत्